विशिष्टायाम् अस्यां शुभतिथौ मम अनादि अविद्या वासनया प्रवर्तमाने अस्मिन् संसार चक्रे महति नानायोनिषु जनित्वा केनापि भाग्य विशेषेण इदानीं मनुष्य जन्म प्राप्तवतः एतत् क्षणपर्यन्तं कृतानां नवविधान महापातक उपपातक आदीनां सद्यः अपनोदन द्वारा श्रीमन्नारायणः कैङ्कर्यरूपं श्री रंगनाथ स्वामिनः कैङ्कर्यरूपं कन्यादानम् अहं करिष्ये। गवाम् अंगेषु तिष्ठन्ति भुवनानि चतुर्दश यस्मात् अस्याः प्रदानेन अतः शान्तिं प्रयच्छ मे गोदानेन श्री रंगनाथ स्वामिनः सुप्रीयता सर्व स्वस्याः आश्रय भूमिः वराहेण समुद्धृत यस्मात् अस्याः प्रदानेन अतः शान्तिं प्रयच्छ मे हिरण्य गर्भस्थं हेम बीजं विभावसोः अनंत पुण्य फलदम् अतः शान्तिं प्रयच्छ मे सालग्राम शिलाचक्रे भुवनानि चतुर्दश यस्मात् अस्याः प्रदानेन अतः शान्तिं प्रयच्छ मे येभिः गोभू हिरण्य सालग्राम दानैः षोडश महादानानि श्री रंगनाथ स्वामिनः सुप्रीयता। जय बोल रंगनाथ भगवान।